इदानीम् अस्माकं कक्षायाः आरम्भं कुर्मः। अहं इदानीं कक्षायाः आरम्भः प्रार्थनया भविष्यति। अहं नेहा भगिनीं प्रार्थये यत् कृपया प्रार्थनया वर्गस्य आरम्भं करोतु इति। नेहा भगिनी। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तौ वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। धन्यवादः नेहा भगिनी। इदानीम् अहम् आचार्यान् प्रार्थये यत् कृपया अद्यतनवर्गस्य आरम्भः भवतु इति। वयम् आरम्भं कुर्मः। मित्रभेदः पञ्चतन्त्रस्य मित्रभेदे इदानीं वयं स्मः। किञ्चित् एकनिमेषेण पूर्वकथां सूचयामि। पिङ्गळको नाम सिंहः, सञ्जीवको नाम वृषभः, तेन सह अत्यन्ता मैत्री। तयोः मैत्रीं दृष्ट्वा अधिकं कष्टम् अनुभवन्ति, दुःखम् अनुभवन्ति एषः दमनकः अनन्तरं करटकः इति द्वौ शृगालौ मन्त्रिणौ। कारणम् इदानीं सद्यस्थितौ पिङ्गळकः वन्यजीवनं त्यक्त्वा ग्राम्यजीवनं करोति सञ्जीवकेन वृषभेण सह। तर्हि तयोः मैत्री अस्ति इति कृत्वा एतयोः उदरपूरणं वा अन्यकार्याणि न भवति इति कृत्वा एतौ कष्टम् अनुभवन्तः स्तः। तर्हि कथञ्चित् पिङ्गळक सञ्जीवकयोः मध्ये या मैत्री अस्ति तस्याः मैत्र्याः विश्लेषणं करणीयम् इति कृत्वा एतस्य प्रवृत्तिः कस्य दमनको नाम शृगालस्य। दमनकस्य उद्देशः तयोः मैत्री विच्छेदः। कथाभ्यन्तरे राजनीतिविषयाः, सामाजिकविषयाः, भिन्न भिन्न अन्य यदा यदा सामाजिकजीवनस्य भिन्न भिन्न विषयाः भिन्न भिन्न कथारूपेण प्रतिपादयन्ति। तत्र अन्तिमे दिने वयम् एकां कथां दृष्टवन्तः। यदा अन्तिमकथा आसीत् चण्डरवशृगालकथा इति कथा आसीत्। चण्डरवशृगालकथया तत्र एवमस्ति, तत्र एकस्य शृगालस्य तत्र नीलपात्रे नीलस्य यत्र नीलवर्णः यत्र भवति तस्मिन् पतितस्य शृगालस्य कथा आसीत्। तदनन्तरम् इदानीं दमनकः कथञ्चित् सञ्जीवकविषये पिङ्गळकस्य मनसि विषं स्थापयित्वा, विरोधस्य विषं स्थापयित्वा इदानीं तमेव कार्यं सञ्जीवकेन सह अपि चलति। तर्हि तयोर्द्वयोर्मध्ये यद् सम्भाषणं चलति तदासीत् गतसप्ताहस्य विषयः। अर्थात् सञ्जीवकस्य तथा दमनकस्य, सञ्जीवकदमनकयोः संवादः आसीत् गतसप्ताहे अस्माकं विषयः। तदग्रे अनुवर्तते अद्यापि। अहं स्क्रीन् शेर् करिष्यामि। तत्र एतत् श्लोकपर्यन्तं वयम् अन्तिमवर्गे वयं दृष्टवन्तः। तत्र एषः अपि यदा एषः सिंहः पिङ्गळकः एतस्य उपरि विरोधं करोति इति श्रुत्वा, वस्तुतः सत्यं नास्ति, दमनकस्य तन्त्रमस्ति, परन्तु तत् श्रुत्वा ज्ञात्वा सः दुःखितः जातः।
तर्हि सः अग्रे कथयेत एतत्पर्यन्तं भावस्निग्धैरपकृतमपि द्वेष्यता याति किञ्चित् छट्यादन्यैरपकृतमपि प्रीतिमेवोपयाति दुर्ग्राह्यत्वात् नृपति मनसां नैकभावाश्रयाणां सेवाधर्म परमगहनो योगिनामप्यगम्यः इति एतश्लोकपर्यन्तम् अस्माकं गतवर्गे अभवत्। इतः पर्यन्तं तत् परिज्ञातमस्ति। सः वदति अन्तिमं वाक्यम् एतत् अस्माभिः दृष्टं। तत् परिज्ञातं मया यत् प्रसादम् असहमानैः समीपवर्तिभिः एषः पिङ्गलकः प्रकोपितः तेन अयं मम अदोषस्यापि एवं वदति इति सः ज्ञातवान्। सञ्जीवकः ज्ञातवान्। किं ज्ञातवान्? तत् परिज्ञातं मया यत् प्रसादम् असहमानैः अर्थात् यदा कस्यचित् प्रसादम् असहमानैः अर्थात् यदा एवमस्ति खलु मम पिङ्गलकस्य मम उपरि प्रसादमस्ति तद्दृष्ट्वा असहमानैः सोढुं न शक्नुवद्भिः कैश्चित् समीपवर्तिभिः पिङ्गलकः प्रकोपितः। पिङ्गलको नाम सिंहः, सः प्रकोपितः इति अहं जानामि। तेन अयं मम अदोषस्य अपि एवं वदति। एतदस्ति तेन मम तु वस्तुतः दोषः एव नास्ति। निर्दोषस्य मम विषये एवं सः वदति। अयं सिंहः मम अदोषस्यापि एवं वदति। उक्तं च इतः अस्माभिः आरम्भः करणीयः। उक्तं च इतः आरम्भः। एतत् सः वदति प्रभो प्रसादमन्यस्य न सहन्तीह सेवकाः सपत्न्य इव संक्रुद्धाः सपत्न्या सुकृतैरपि इति अस्ति श्लोकः। तत्र प्रभो प्रसादमन्यस्य न सहन्तीह सेवकाः किमस्ति? सपत्न्य इव संक्रुद्धाः सपत्न्या सुकृतैरपि। तत्र एवं भवति। तत्र एवमस्ति प्रभोः अन्यस्य प्रसादं सेवकाः न इह सहन्ति इति अस्ति। सेवकाः स्वप्रभुः अन्यस्मिन् प्रसादं कुर्वन्ति यत् तद् न सहन्ते। प्रभो तत्र एवमस्ति। प्रभु एक लोकस्वभावः तदेव उक्तमस्ति। किम् उक्तमस्ति? यत् सेवकाः स्वप्रभुः अन्यस्मिन् प्रसादं कुर्वन्ति यत् तद् न सहन्ते। कथं? यथा कुपिताः सपत्न्याः सत्कार्यैः अपि कुप्यन्ति तथा। यथा सपत्नी भवति, यदा यस्य 2 वा 3 तिस्रः पत्न्यः सन्ति, 2 वा 3, तर्हि एका पत्नी उत्तमं कार्यं करोति चेदपि अपरा पत्नी तस्याः उपरि कोपं करोति इव। यथा सपत्न्याः सत्कार्यैः अपि कुप्यन्ति तथा इति। एवं प्रभोः कस्यचित् उपरि प्रसादः इति सेवकाः न सन्ति। भवति चैव यद्गुणवत्सु समीपवर्तिषु गुणहीनानां न प्रसादो भवति। तद् सत्यमस्ति लोके। यदा एवमस्ति एवमपि भवति। किं? गुणवन्तः जनाः यदा समीपे भवन्ति तर्हि गुणहीनानां विषये राज्ञः प्रसादः तु न भवति। एतत् लोके सत्यमस्ति। यदा गुणवन्तः पार्श्वे सन्ति 5 जनाः, तर्हि ये गुणहीनाः तिष्ठन्ति तेषां विषये प्रसादः तु न भवत्येव। तद् लोकस्वभावः। उक्तं च लोके कथयति एवं। लोके यदुक्तमस्ति, किं लोके उक्तमस्ति? गुणवत्तरपात्रेण छाद्यन्ते गुणिनां गुणाः रात्रौ दीपशिखा कान्तिः न भानौ उदिते सति इति वदति। तत्र एवमस्ति। गुणवत्तरपात्रेण छाद्यन्ते गुणिनां गुणाः रात्रौ दीपशिखा कान्तिः न भानौ उदिते सति इति अस्ति। न भानौ उदिते सति इत्युक्ते किमस्ति? तत्र एवमस्ति। श्लोके अस्ति अधिकगुणशालिना किं भवति? गुणवत्तरपात्रेण।
गुणवत्तरपात्रेण, गुणवत्तर इत्युक्ते अधिकगुणसम्पन्नैः इत्यर्थः। अर्थात् येषाम् गुणाः सन्ति अथवा अधिकगुणशालिना किं भवति, गुणिनाम् इत्युक्ते सामान्यगुणवतां गुणाः किं भवति, सामान्यगुणवतां गुणाः छाद्यन्ते इत्युक्ते आच्छाद्यन्ते, तद् किञ्चित् तमस्क्रियन्ते अथवा आच्छादितं भवति इत्यर्थः। इत्युक्ते गुणवत्तरपात्रेण सामान्यगुणिनां गुणाः छाद्यन्ते। कारणं सर्वदा येषाम् अधिकगुणः भवति सः एव हैलैटेड् भवति, सः एव दृश्येत सर्वत्र। तर्हि एवमस्ति। तर्हि रात्रौ कथं, रात्रौ दीपशिखा कान्तिः न भानौ उदिते सति। दीपशिखायाः कान्तिः रात्रौ भवत्येव, दीपशिखायाः कान्तिः रात्रौ भवत्येव, परन्तु हरिः ओम्। कदाचित् आचार्यः आगतः। क्षम्यतां, अस्तु, तत्र एतत् किं वदामि, आन्लैन् समस्या। हा, तर्हि रात्रौ दीपशिखाकान्तिः बाणौ उदिते सति न भविष्यति, तत्र एवमस्ति। तर्हि तत्र एतदुक्त्वा सः पुनः अग्रे गच्छति। एकनिमेषः। अग्रे गच्छामः। एकनिमेषं क्षम्यतां। दमनकः आह। तर्हि एवमुक्तं। तर्हि इदानीं किं ज्ञातं, गुणवत्तरपात्रेण छाद्यन्ते गुणिनां गुणाः रात्रौ दीपशिखाकान्तिर्न भानौ उदिते सति। एवं यदा सूर्यप्रकाशे सति दीपशिखायाः कान्तिः तु न भवत्येव इति उक्तं। दमनकः आह। इदानीं सः किं वदति, भो मित्र, यद्देवं तन्नास्ति ते भयं, प्रकोपितोऽपि सः दुर्जनैः तव वचनरचनया प्रसादं यास्यति। किं वदति एषः, तर्हि एवं भवता चिन्ता न करणीया। यदि पिङ्गलकस्य उपरि मनसि केनापि एवमेवं भवद्विषये विरोधः उत्पादितः तर्हि भवता चिन्ता न करणीया। यद्येवं तन्नास्ति ते भयं, प्रकोपितोऽपि सः दुर्जनैः तव वचनरचनया प्रसादं यास्यति। यदि दुर्जनैः सः प्रकोपितः अपि चेत्, अर्थात् अन्यैः दुर्जनैः सः पिङ्गलकः प्रकोपितः चेदपि भवतः वचनरचनया इत्युक्ते भवतः वाक्चातुर्येण किं कर्तुं शक्नोति, सः प्रसादं यास्यति, सः भवतुपरि प्रसन्नः भवेत्, इत्युक्ते प्रसन्नतां प्राप्नोति इति भवता चिन्ता न करणीया इति तस्य कथनम् इति एवम् उक्तवान्। परन्तु एतत् श्रुत्वा अनन्तरं सः एवं वदति, एतत् श्रुत्वा सञ्जीवकः कथयति स आह। किं वदति सः, न युक्तम् उक्तं भवता, परन्तु भवता उक्तं सम्यक् नास्ति, तथा नास्ति। यदा कोऽपि अन्येन शीघ्रं कर्तुं न शक्नोति, किं कर्तुं न शक्नोति, तस्मात् बहिरानेतुं वयं न शक्नुमः तं। तदेव उक्तं,
भोः न युक्तम् उक्तं भवता भवता यदुक्तं तद् पूर्णरूपेण युक्तं नास्ति। किमर्थं? लघूनामपि दुर्जनानां मध्ये मध्ये वस्तुं न शक्यते। एवमस्ति, तत्र एवमस्ति यद् एवं एवं वदति सः। किं वदति? न युक्तम् उक्तं भवता लघूनामपि दुर्जनानां मध्ये वस्तुं न शक्यते इत्युक्ते एवम् अस्ति, लघूनां दुर्जनानां मध्ये वासः न उचितः। लघूनामपि दुर्जनानां मध्ये कदाचित् अन्ये भवन्ति, ते लघवः भवन्ति, बहु एवं किमपि न भवति। परन्तु दुर्जनाः अल्पाः भवन्तु, तथापि तैः सह निवासः इति तु तद् योग्यं नास्ति। कारणं तत् कष्टं भवति, वस्तुं न शक्यते। उपायान्तरं विधाय ते नूनं घ्नन्ति। अरे इदानीं कदाचित् अहं रक्षितः भवामि, कथंचित् रक्षितः भवामि, परन्तु यदि ते दुर्जनाः भवन्ति, ते अन्यत् उपायं स्वीकृत्य ते नूनं तु घ्नन्ति एव। ते निश्चयेन मां मारयन्ति। अद्य नास्ति चेत् श्वः तु भवत्येव, तत्र संशयः नास्ति। कदाचित् अद्य अहं परिहरामि, कथं करिष्यामि, परन्तु यदि ते दुर्जनाः मम उपरि यदि तेषां विरोधः अस्ति, ते अद्य त्यजन्ति, परन्तु श्वः अन्यम् उपायं स्वीकृत्य मां मारयन्ति एव इति कः वदति? इति सञ्जीवकः वदति। अनन्तरं सः तस्मिन् विषये एकलोकोक्तिं दर्शयति। एवमस्ति लोके बहवः पण्डिता क्षुद्रा सर्वे मायोपजीविनः कुर्युः कृत्यमकृत्यं वा उष्ट्रे काकादयो यथा इति सः वदति। किमस्ति? बहवः पण्डिता क्षुद्राः सर्वे मायोपजीविनः कुर्युः कृत्यमकृत्यं वा उष्ट्रे काकादयो यथा। कथमस्ति? यदा क्षुद्रविचारशीलाः क्षुद्राः दुष्टविचारशीलाः बहवः, अनन्तरं मायोपजीविनः मायामाश्रित्य कपटतामाश्रित्य ये जीवन्तः पण्डिताः सन्ति, ते सर्वे मिलित्वा किं कर्तुं कृत्यम् अकृत्यं वा कुर्युः, कृत्यं वा अकृत्यं वा अविचार्य कुर्वन्ति। कथमिव? यथा काकादयः उष्ट्रे कृतवन्तः। यदा काकादयः केचन जन्तवः कथम् उष्ट्रस्य उपरि एवं षड्यन्त्रं कृतवन्तः, तद्वत् इति एककथायाः सूत्रं स्थापितवान् सः। तत्र एकस्याः कथायाः सूत्रं तत्र उष्ट्रे काकादयः उष्ट्रे इव बहवः क्षुद्रयामाश्रित्य ये जीवनं कुर्वन्ति, तादृशाः पण्डिताः मिलित्वा कृत्यं वा अकृत्यं वा अविचार्य कुर्वन्ति इति। तर्हि तत्र उष्ट्रे काकादयः इति वाक्यं स्वीकृत्य दमनकः पृच्छति, कथमेतत्? एतत् किमस्ति? एतत् कथम् इति सः अवदत्। सः अब्रवीत्। कः अब्रवीत्? सञ्जीवकः एकां कथां पुनरपि तत्र प्रतिपादयति। सा कथा अस्माकम् अद्यतनकथा उष्ट्रकाकादिकथा इति अस्ति। अद्यतन अस्माकं कथा उष्ट्रकाकादिकथा इति अस्ति। कस्मिंश्चित् वनप्रदेशे मदोत्कटो नाम सिंहः प्रतिवसति स्म। तत्र एवमस्ति, कस्मिंश्चित् वनप्रदेशे सिंहः प्रतिनिवसति। एकः सिंहः, तस्य नाम अस्ति मदोत्कटः इति। मदोत्कटः इति तस्य नाम जीवति स्म। तस्य च अनुचराः अन्ये द्वीपि वायस गोमायवः सन्ति। तस्य अनुचराः के सन्ति? एकः द्वीपी अस्ति। द्वीपी नाम चित्रकः, लेपर्ड् इति वदति इंग्लिश् भाषायां। चित्रकः इति एक व्याघ्रविशेषः लघु, यदा चित्रकः इति वदति द्वीपी। अनन्तरम् अपरः एक वायसः काकः, गोमायु इति कश्चन शृगालः। गोमायु इत्युक्ते शृगालपर्यायः। तर्हि एवं तस्य त्रयः अनुचराः आसन्। कस्य? एतस्य किं तस्य नाम किमस्ति? मदोत्कटः। मदोत्कटो नाम सिंहः। सिंहस्य एवं त्रयः अनुचराः आसन्। एते किं कुर्वन्ति? तत्र एवम् अभवत्। तत्र अग्रे कथा गच्छति। तत्र एवमस्ति, अथ
कदाचित् तैः अर्थभ्रष्टः प्रथमको नाम उष्ट्रः एते कदाचित् तैः इतस्ततः भ्रमद्भिः एते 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 त्रयः इतस्ततः भ्रमणं कुर्वन्ति स्म। तस्मिन् सन्दर्भे कश्चन क्रथनकः नाम उष्ट्रः दृष्टः। सः सार्थभ्रष्टः आसीत्। यदा सार्थः इत्युक्ते यदा वस्तूनां व्यवहारार्थम् इतस्ततः यः गणः गच्छति सार्थः इति उच्यते। सार्थः इति उच्यते। सार्थः इत्युक्ते व्यापारी सङ्घः। तस्मात् यदा ते किञ्चित् गमनकाले तेषां यदा तत्र वृषभाः भवति, सञ्जीवकः अपि तादृशः एव अस्ति। तर्हि तादृशः कश्चन उष्ट्रः सः भारं वोढुम् असमर्थः जातः स्यात्, तदा ते तत्रैव त्यक्त्वा गच्छन्ति, ते अग्रे न नयन्ति। ते तादृशः सार्थभ्रष्टः। सार्थभ्रष्टः क्रथनको नाम उष्ट्रः दृष्टः। एते त्रयः एते मिलित्वा उष्ट्रं दृष्टवन्तः। एते न जानन्ति स्म तत्र एवं एते सर्वे कदाचित् तैः एते चत्वारः अपि सन्ति। अतः कदाचित् तैः इतस्ततः भ्रमद्भिः सार्थभ्रष्टः क्रथनको नाम उष्ट्रः दृष्टः। अथ सिंह आह। तर्हि मधुत्कटः उक्तवान्, अहो अपूर्वमिदं सत्त्वं। सः जीवने प्रथमवारम् उष्ट्रं दृष्टवान्। कः? मधुत्कटः, सिंहः। अहो अपूर्वमिदं सत्त्वं तत् ज्ञायतां किमेतत् आरण्यको वा आरण्यकं वा ग्राम्यं वा? अरे एतत् सत्त्वम् आरण्यकं सत्त्वं वा अथवा ग्राम्यं वा? एतत् कथमस्ति इति वयं किञ्चित् अन्विष्यताम् इति पृष्टं। तत् श्रुत्वा वायसः आह, भो स्वामिन्, ग्राम्योऽयम् उष्ट्रनाम जीवविशेषः तव भोज्यः तद्व्यापाद्यताम् इति वदति। कः वदति? वायसः वदति। काकः किं वदति? भो स्वामिन्, अयम् उष्ट्रनाम ग्राम्यः। एषः ग्राम्यः जीविः, प्राणिः, जीवविशेषः इति। ग्राम्यः जीवविशेषः भोज्यः, एतद् भोक्तुं योग्यमस्ति। तद्व्यापाद्यतां, तं मारयतु इति। तद्व्यापाद्यतां, तस्य मारणं करोतु इति सः वदति। अयं भवतः आहाराय योग्यः अस्ति, अतः एतं मारयतु इति उक्तं च तत्र अग्रे गच्छति। तर्हि एवं मारयतु इति वदति। परन्तु सिंहः वदति, गृहमागतः सः, तस्य राज्यं तत्, तस्मिन् राज्ये तस्य पुरतः आगतः एषः। तर्हि सिंहस्यापि कश्चन नियमः अस्ति। सिंहः किं वदति? नाहं गृहमागतं हन्मि, मम स्वभावः नास्ति तत्। गृहं यः आगच्छति तस्य हननम् अहं न करिष्ये, स मम नियमः इति सिंहः वदति। नाहं गृहम् आगतं हन्मि उक्तं च। तत्र पश्यतु, एतत् सर्वं लोकतत्त्वं तत्र आयाति। सः वदति, एवं कथितमस्ति किं, एषः तु मम गृहम्, एतत् मम अरण्यम्, अत्र आगतवान् अस्ति। कारणं तथा एवम् उक्तमस्ति, गृहे शत्रुमपि प्राप्तं विश्वस्तम् अकुतो भयं, यो हन्यात् तस्य पापं स्यात् शतब्राह्मणघातजम् इति अस्ति। सः वदति, गृहे प्राप्तं शत्रुमपि, कीदृशं शत्रु? विश्वस्तम् अकुतो भयम्, अर्थात् विना भयं, निर्भयं विश्वासेन गृहम् आगच्छन्तं शत्रुमपि। स्वगृहम् आगच्छति, स शत्रुः स्यात्, परन्तु सः भयेन विना गृहम् आयाति, निर्विशङ्कतया सः गृहम् आयाति। तादृशः शत्रुः एव गृहम् आगच्छति चेदपि तस्य वधः न करणीयः इति वदति। गृहे शत्रुमपि प्राप्तं विश्वस्तम् अकुतो भयं, यो हन्यात् तस्य पापं स्यात्। यः हननं करोति तस्य पापं भवति। कीदृशं? शतब्राह्मणघातजम् इति अस्ति। शतब्राह्मणानां वधमिव, शतब्राह्मणानां हननमिव तादृशं पापं प्राप्नोति इति। गृहम् आगच्छन्तं शत्रुमपि यदि मारयति चेत् तथा तदुक्त्वा अग्रे गच्छति। तद् अभयप्रदानं दत्त्वा मत्सकाशम् आनीयताम्, येन अस्य आगमनकारणं पृच्छामि। तर्हि सिंहः इदानीं वदति, सिंहः मधोत्कटः, सिंहः वस्तुतः दयावान् भवति। अत्र तद् अभयप्रदानं दत्त्वा
मत्सकाशम् आनीयताम्, तं मम समीपम् आनयतु, येन अस्य अस्य आगमनकारणं पृच्छामि, स किमर्थम् आगतवान् इति तत् पृच्छामि। अथ असौ सर्वैरपि विश्वास्य अभयप्रदानं दत्त्वा मदोत्कटसकाशम् आनीतः, प्रणम्य उपविष्टश्च। एते किं कृतवन्तः? अथ असौ सर्वैरपि अन्यै तत्र समीपं गत्वा विश्वास्य अभयप्रदानं दत्त्वा, अर्थात् विश्वासं स्थापयित्वा तस्मिन् विश्वासम् उत्पाद्य अभयप्रदानं दत्त्वा तं सिंहस्य समीपम् आनीतवन्तः। सः क्रथनकः प्रणम्य उपविष्टः च, अर्थात् तस्य पुरतः उपविष्टवान्, सिंहस्य पुरतः प्रणम्य उपविष्टवान्। ततः तस्य पृच्छतः तेन आत्मवृत्तान्तः सार्धभ्रंशसमुद्भवः निवेदितः। एतत् श्रुत्वा ततः तस्य पृच्छतः यदा सः प्रश्नं पृष्टवान् तदा तेन क्रथनकेन आत्मवृत्तान्तः, स्वकथनं, स्वजीवनस्य चरित्रं किं सार्धभ्रंशसमुद्भवः, अर्थात् सार्थ यदा एतदस्ति खलु, किं तेषां यूथमस्ति, कथं सः ततः भ्रष्टः जातः इत्यादि सार्धभ्रंशसमुद्भवः निवेदितः इति वृत्तान्तं निवेदितवान्। सिंहेन उक्तं, किमुक्तं? भो क्रथनक, मा त्वं ग्रामं गत्वा भूयोऽपि भारोद्वहन कष्टभागी भूयाः। हे भवान्, हे क्रथनकाः, मा त्वं ग्रामं गत्वा, इतः परं भवान् ग्रामं मा गच्छतु, मा ग्रामं गत्वा भूयोऽपि भारोद्वहन कष्टभागी भूयाः। भवान् ग्रामं गत्वा भारोद्वहनस्य कष्टम् इतः परं मा अनुभव इति। भूयोऽपि भारोद्वहन कष्टभागी न भूयाः इति। अर्थात् तत्र इतः परं भवान् तत्र गत्वा तत्र एवं न भवेत्, भवतः कष्टं न भवेत् इति। भवान् पुनरपि तत्र गत्वा भारवहन कष्टं मा अनुभवतु। किं वदति पुनः? तदत्रैव अरण्ये निर्विशङ्कः, तदत्रैव अरण्ये निर्विशङ्कः मरतकसदृशानि षष्पाग्राणि भक्षयन् मया सह सदैव वस इति वदति। अर्थात् किं? तथा अत्रैव अरण्ये निर्विशङ्कः, निस्सन्देहः, किम् अस्मिन् अरण्ये किं खादित्वा? मरतकसदृशानि, मरतकवर्णयुक्तानि हरितवर्णानि षष्पाग्राणि, तृणाग्राणि, बालतृणानि, षष्पाग्राणि इति बालतृणानि भक्षयन् मया सह सदैव वस, चिरं मया सह जीवनं कुरु इति। सः मया सह भवान् वसतु इति उक्तवान्। सोऽपि तथा इत्युक्त्वा तेषां मध्ये विचरन् न कुतोपि भयमिति सुखेन आस्ते। इदानीं सिंहः एव अभयं दत्तवान्। यदि सिंहः अभयं ददाति, अन्यः कः तस्य उपद्रवं कर्तुं शक्नोति? सः अपि निश्चिन्तः जातः। सोऽपि तथा इत्युक्त्वा तेषां मध्ये, तेषां समूहे विचरन् न कुतोपि भयमिति सुखेन आस्ते, अर्थात् कुतश्चिदपि तस्य भयं नास्ति इति सः तत्र सम्यक् तस्य एतद् जीवनं तत्र सः कृतवान् इति। तत्र कुतश्चिदपि भयविरहितः सन् आनन्देन सः वसति स्म। अथ अपरदिने, इदानीं कथायाः किञ्चित् ट्विस्ट् आरभते इतः। अथ अन्येद्युः मदोत्कटस्य महागजेन अरण्यचारिणा सह युद्धम् अभवत्। अपरे दिवसे केनचित् मदगजेन सह अरण्यचारिणा महागजेन सह सिंहस्य युद्धम् अभवत् वने। अथ अन्येद्युः मदोत्कटस्य किं मदोत्कटस्य अरण्यचारिणा सह युद्धम् अभवत्। ततः तस्य दन्तमुसलप्रहारैः व्यथा सञ्जाता। यदा युद्धम् अभवत् तस्मिन् सन्दर्भे किं जातं? तस्य दन्तस्य अनन्तरं दन्तमुसलप्रहारैः, दन्तेन तथा मुसलेन यदा हस्तेन च प्रहारैः किं जातं? तत्र व्यथा सञ्जाता, तत्र किञ्चित् व्यथा सञ्जाता। व्यथितः कथमपि प्राणैः न वियुक्तः,
अर्थात् वस्तुतः सः मरणप्रायः जातः सिंहः गजस्य आक्रमणेन बहु व्यथा जाता, पीडा जाता, तेन अस्य महती पीडा सञ्जाता। कथमपि सः स्वस्य प्राणान् रक्षितवान्, तस्य मरणं न अभवत्, तावदेव सम्यक् पीडितः जातः सिंहः। इदानीं सिंहः पीडितः जातः चेत् सः किमपि इदानीम् अन्यस्य कस्यापि मृगयां कर्तुं न शक्नोति, किमपि खादितुं न प्राप्नोति इति आपतितम्। अथ शरीर असामर्थ्यात् न कुत्रचित् पदमपि चलितुं शक्नोति। शरीरस्य तावती पीडा जाता। तावती पीडया शरीर दौर्बल्यात् सिंहः एकं पदमपि चलितुं न शक्नोति। तस्य तावती शरीरवेदना जाता, पीडा जाता। सः इदानीं किञ्चिदपि अग्रे चलितुं न शक्नोति। आयुष्यशः सः केवलं मृतः नास्ति, तादृशी स्थितिः जाता। इदानीं किम् अभवत् इति पश्यामः। तत्र तेपि सर्वे काकादयः अप्रभुत्वेन क्षुधाविष्टाः परं दुःखं भेजुः इति। तत्र किं जातं? तत्र एवम् अभवत्, इदानीं सिंहः मृगयां न करोति चेत् मांसं न प्राप्नोति। एते त्रयः अपि सिंहस्य अन्य जन्तूनां ग्रहणेन एतेषां जीवनं चलति स्म। एते सर्वे परोपजीविनः आसन्। तर्हि किं जातं? तेपि सर्वे काकादयः अप्रभुत्वेन इत्युक्ते पूर्वं सः आहारं व्यवस्थापयति स्म अनुचराणां कृते। इदानीं तथा न शक्यते। राज्ञः प्रसादस्य अभावात् किं जातम्? अप्रभुत्वेन क्षुधाविष्टाः, बुभुक्षया पीडिताः, क्षुधया पीडिताः परं दुःखं भेजुः इत्युक्ते ते महत् दुःखम् अनुभूतवन्तः। अथ तान् सिंहः प्राह। इदानीं ते मिलित्वा ते सर्वे अथ तान् सिंहः प्राह। इदानीं तदा यदा सर्वे मिलित्वा तान् सिंहः वदति। सिंहः तान् उद्दिश्य एवम् उक्तवान्, भोः अन्विष्यतां कुत्रचित् किञ्चित् सत्त्वं येन अहम् एतामपि दशां प्राप्तः। कुत्रचित् कथं येन अहम् एतां दशां प्राप्तः तद् हत्वा युष्मद् भोजनं सम्पादयामि। स वदति, भोः अन्विष्यतां, भवन्तः किञ्चित् अन्वेषणं कुर्वन्तु। किं? कुत्रचित् किञ्चित् सत्त्वं, किमपि मृगविशेषं प्राप्नोति वा, जन्तुविशेषं, प्राणिविशेषं प्राप्नोति वा इति किञ्चित् अन्विष्यतां। येन अहम् एतामपि दशां प्राप्तः, एतां दशां प्राप्तः अहमस्मि। इदानीं महती पीडा अस्ति, तथापि यदि ईदृश्याम् अवस्थायामपि युष्मद्भोजनं सम्पादयामि, तत् हत्वा, अर्थात् यं कमपि प्राणिविशेषं दर्शयति चेत् अहं पशुं मारयित्वा भवतां भोजनं कल्पयामि, अहं सम्पादयामि। किञ्चित् दर्शयतु, कुत्रचित् किमपि अस्ति वा न वा इति, किमपि तत्र एतद् किं वदामः, जन्तुविशेषः अस्ति वा इति किञ्चित् अस्ति चेत् मां सूचयतु, अहं तं हत्वा, मम अवस्था बहु कठिना अस्ति, तथापि तं हत्वा अहं भवतः भोजनस्य व्यवस्थां कल्पयामि इति। अथ ते चत्वारोऽपि भ्रमितुम् आरब्धाः। यावन्न किञ्चित् सत्त्वं पश्यन्ति तावत् वायससृगालौ परस्परं मन्त्रयतः। किम्? अथ ते चत्वारः अपि भ्रमितुम् आरब्धाः, अर्थात् भ्रमणं कर्तुम् आरब्धवन्तः। कुत्र किं प्राप्नोति इति भ्रमणं कर्तुम् आरब्धवन्तः। यावन्न किञ्चित् सत्त्वं पश्यन्ति, किमपि न प्राप्तं, तत्र किमपि प्राणिविशेषं ते तत्र द्रष्टुम् असमर्थाः। तावत् वायससृगालौ परस्परं मन्त्रयतः। एतौ द्वौ वायससृगालौ परस्परं मन्त्रयतः। किं परस्परं मन्त्रयतः? शृगालः आह, भो वायस, किं प्रभूतभ्रान्तेन वयम् अयम् अस्माकं प्रभोः क्रथनकः विश्वस्तः तिष्ठति, तदेनं हत्वा प्राणयात्रां कुर्मः। पश्यतु, तदेव मूर्खपण्डिताः इति पूर्वमुक्तम्। यदा इदानीं पश्यतु, तेषां बुद्धिः कुत्र चलति इति पश्यतु। एषः किं प्रभूतभ्रान्तेन, वयं किमर्थम् एतावत् इतस्ततः इदानीं
इतस्ततः भ्रमणं कुर्मः अधिकभ्रमणेन किं प्रयोजनम् अयम् अस्माकं प्रभोः क्रथनकः विश्वस्तः तिष्ठति इदानीम् अत्र अस्माकं क्रथनको नाम उष्ट्रः अस्माकं पुरतः अस्ति खलु अस्माकं राज्ञः विश्वासपात्रमस्ति तं खादामः एतं मारयित्वा प्राणधारणं कुर्मः प्राणयात्रां कुर्मः इति एतत् श्रुत्वा वायसः आह अरे एतत् सत्यं युक्तमुक्तं सः अपि दुष्टः सोऽपि तादृशमेव चिन्तयति युक्तमुक्तं भवता परं स्वामिना तस्य अभयप्रदानं दत्तमस्ति न वध्यः अयम् इति अरे सत्यमस्ति भवता उक्तं परन्तु एका समस्या अस्ति का समस्या सः तस्मै उष्ट्राय अस्माकं स्वामिना किं दत्तमस्ति अभयप्रदानं दत्तमस्ति न वध्यः अयम् इति नियमः सः हन्तुं योग्यः नास्ति न वध्यः इति आदेशः अस्ति शृगालः आह भो वायस अहं स्वामिनं विज्ञाप्य तथा करिष्ये यथा स्वामी वधं करिष्यति शृगालः वदति बुद्धिमान् अस्ति सः वदति अरे काका अहमेवं करिष्यामि अहं स्वामिनं विज्ञाप्य स्वामिनः समीपं गत्वा विज्ञाप्य किं करिष्ये यथा स्वामी तस्य वधं करिष्यति तादृशम् अहं करिष्ये अर्थात् स्वामी तस्य हननं करिष्यति अर्थात् तस्य हननं करिष्यति तादृशं कार्यम् अहं करिष्यामि इति भवान् चिन्ता मा करोतु इति सः वदति स्वामिनं विज्ञाप्य तस्य तथा करिष्यामि येन सः तस्य वधं करिष्यति तत्तिष्ठन्तु भवन्तः अत्रैव यावदहं गृहं गत्वा प्रभोः आज्ञां गृहीत्वा च आगच्छामि भवन्तः सर्वे अत्रैव तिष्ठन्तु अहं किं करिष्यामि अहम् इदानीं गृहं गत्वा प्रभोः सिंहस्य आज्ञां स्वीकृत्य पुनः अत्र आगच्छामि एवम् अभिधाय सत्वरं सिंहमुद्दिश्य शृगालः प्रस्थितः एतद् वक्तुं स्वामिनः अनुमतिं स्वीकर्तुं सः तत्र कुत्र गतवान् सः शीघ्रमेव सिंहस्य समीपं गत्वा एवं निवेदयति सिंहम् आसाद्य इदम् आह किं स्वामिन् समस्तं वनं भ्रान्त्वा वयम् आगताः महोदय वयं पूर्णं वनं भ्रमणं कृत्वा अत्र आगताः न किञ्चित् सत्त्वम् आसादितः कमपि प्राणिविशेषं कुत्रापि वयं न प्राप्तवन्तः तत् किं कुर्मः वयम् इदानीं वयं किं कर्तुं शक्नुमः सम्प्रति वयं बुभुक्षया पदमेकमपि प्रचलितुं न शक्नुमः इदानीं किमस्ति अस्माकं स्थितिः कीदृशी अस्ति सम्प्रति वयं बुभुक्षया अत्यन्तं बुभुक्षा अस्ति बुभुक्षया पदमेकमपि अग्रे गन्तुं वयं न शक्नुमः देवोऽपि पथ्याशी वर्तते पथ्याशी इत्युक्ते पथ्याहारमेव सेवते अर्थात् भवतापि नियमः अस्ति भोजनस्य एवं भवान् यत्किमपि प्राप्नोति तत्तु न खादति देवोऽपि पथ्याशी वर्तते तद् यदि देवादेशः भवति तदा क्रतनकपिशिदेन अद्य पथ्यक्रिया क्रियते अर्थात् भवतः कृते यदि भवतः आज्ञा अस्ति अनुमतिः अस्ति चेत् किं कुर्मः क्रथनकपिशदेन क्रथनकस्य मांसेन अद्य पथ्यक्रिया क्रियते इत्युक्ते भवतां पथ्यक्रियां वयं कुर्मः पथ्याहारं सम्पादयामः इति पथ्यक्रिया क्रियते इति अथ सिंहः तस्य तद्दारुणं वचनम् आकर्ण्य सकोपमिदमाह सिंहस्य महान् कोपः जातः एतत् श्रुत्वा सिंहस्य महान् कोपः जातः सिंहः तस्य दारुणं वचनम् आकर्ण्य तस्य अत्यन्तं क्रूरं वचनं श्रुत्वा सकोपम् इदमाह कोपेन सः कथयति किं कथयति धिक्पापाधमा अरे दुष्टा पापी इति वदति सः तत् श्रुत्वा तत्र सः वदति एवं वदति सः एतत् श्रुत्वा तस्य महान् कोपः जातः तत्र कोपेन सः एतस्य उपरि एवं करोति धिक्पापाधमा यदि पुनः एवं वदति तर्हि तत्क्षणमेव भवन्तं त्वां यदि
यद्येवं भूयो वदसि तत्त्वां तत्क्षणमेव वदिष्यामि। भवन्तम् इदानीम् अस्मिन् क्षणे एव अहं वदिष्यामि। यतः मया तस्य अभयप्रदानं प्रदत्तम्। अरे अहं तस्मै अभयप्रदानं दत्तवान्, स्वयमेव व्यापादयामि। उक्तं च, पश्यतु, यस्मै अभयप्रदानं दत्तं तस्मै तं पुनः कथम् अहं स्वयमेव व्यापादयामि। सः वदति उक्तं च लोके कथितमस्ति। किं कथितमस्ति? न गोप्रदानं न महीप्रदानं न चान्नदानं हि तथा प्रधानं यथा वदन्तीह बुधः प्रधानं सर्वप्रदानेषु अभयप्रधानम् इति अस्ति। लोके एवमस्ति। गोप्रदानं न, महीप्रदानं भूप्रदानं न, अन्नदानमपि न प्रधानं न। अर्थात् गोप्रदानं प्रधानं न, भूप्रदानं प्रधानं न, अन्नदानमपि प्रधानं न। किं बुधाः किं वदन्ति? सर्वप्रदानेषु अभयप्रधानं प्रधानम् इति वदन्ति। सर्वविधदानेषु अभयदानं, कस्मैश्चित् अभयं ददाति इति तदेव दानेषु अत्यन्तं प्रधानम् इति बुधाः कथयन्ति। तदेव न गोप्रदानं न च महीप्रदानम्। एवमस्ति तत्र, एवमस्ति किं किं पंडिताः वदन्ति, सर्वेषु दानेषु अभयदानमेव अत्यन्तं प्रधानं। गोदानं भूमिदानम् अन्नदानं वा न तथा प्रधानं यथा अभयदानम् इति। तश्रुत्वा शृगालः आह, स्वामिन्, यदि अभयप्रदानं दत्त्वा वधः, शृगालः कथं विषयं परिवर्तते इति पश्यतु। सः कथं तस्य मनः परिवर्तनाय तस्य प्रयत्नः इति पश्यतु। यदि अभयप्रदानं दत्त्वा वधः क्रियते तदेष दोषः, तदैष ते दोषः भवति। एवं वदति सः। अभयप्रदानं कृत्वा यदि तस्य वधः क्रियते, तस्य वधं करोति, तर्हि तद् एषः ते दोषः भवति। परन्तु पुनः यदि देवपादानां भक्त्या सः आत्मनः जीवितव्यं स्वयमेव प्रयच्छति ततो न दोषः। यदि भवत्पुरतः आगत्य स्वजीवनं त्यजति भवतः कृते तर्हि तत्र दोषः नास्ति। यदि भवान् वधं करोति चेत् दोषः अस्ति। तद्यदि सः स्वयमेव आत्मानं वधाय नियोजयति तदा वध्यः। सः वदति, यदि सः उष्ट्रः क्रथनकः स्वयमेव आत्मानं वधाय नियोजयति, भवत्पुरतः आगत्य मां मारयतु भवान् इति कथयति चेत् तदा वध्यः। अन्यथा अस्माकं मध्यात् एकतमः वध्यः इति। एवं चेत् अस्माकं मध्यात् एकस्य हननं कृत्वा भवान् भवतः भोजनं करोतु इति वदति सः। बहु नियोजनं चलति तस्य। यतः देवपादाः पथ्याशिनः क्षुन्निरोधात् अन्यादृशीं दशां यास्यन्ति इति अस्ति। अर्थात् यदि एवमपि अस्ति, अर्थात् भवान् यदि एवं स्थिते सति भवतां स्थितिः एवं न भवेत्। अर्थात् भवान् पथ्याहारेण विना भवतः मरणमिति तद् योग्यं नास्ति इति सः कथयति। तद् एवमस्ति। अन्यथा अस्माकं यतः देवपादाः पथ्याशिनः, देवपादाः कीदृशः? देवपादाः पथ्याशिनः। तस्मात् किमस्ति? छिन्निरोधात् अन्यादृशीं दशां यास्यन्ति। अर्थात् भवान् यदा भवतः बुभुक्षा अस्ति, तत्र बुभुक्षा निरोधात् अनिर्वचनीयां गतिं प्राप्स्यति। तद् योग्यं नास्ति। तत् किमेतैः प्राणैः अस्माकं? यदि भवान् एवं कष्टम् अनुभवति चेत् अस्माकं प्राणैः किमस्ति? किं वयं जीवामः पुनः? ये स्वाम्यर्थेन यास्यन्ति। अरे अस्माकं प्राणाः स्वामिनः कृते, भवत्कृते अस्माकं प्राणाः इति सः कथयति। अपरं यदि स्वामिपादानां किञ्चित् अनिष्टं भविष्यति तदा पश्चादपि अस्माभिः वह्निप्रवेशः कार्यः।
यदि भवते किमपि कष्टं भवति तर्हि वयं किमर्थं जीवेम, वयमपि अग्निप्रवेशं कुर्मः इति किं वा प्रयोजनं। यदि भवतः किमपि अनिष्टं भविष्यति तदा तु अस्माभिः अग्निप्रवेशं कृत्वा वयं अस्माभिः प्राणत्यागः करणीयः एव भविष्यति इति उक्तं च। तत्र लोके एवं कथितमस्ति किं यस्मिन् कुले यः पुरुषप्रधानं स सर्वयत्नैः परिरक्षणीयः तस्मिन् विनष्टे हि कुलं विनष्टं न नाभिभङ्गे ह्यरका वहन्ति इति। कथमस्ति? यस्मिन् कुले यः पुरुषप्रधानं सः सर्वयत्नैः परिरक्षणीयः इति अस्ति। अर्थात् यस्मिन् कुले यः पुरुषः प्रधानमस्ति सः सर्वयत्नैः परिरक्षणीयः। किमर्थं? तस्मिन् विनष्टे हि कुलं विनष्टं। यदि तस्य विनाशः भवति, तस्य नाशः भवति, तर्हि तत् कुलमेव विनष्टं भवति। कथमिव? नाभिभङ्गे ह्यरका वहन्ति। यदा चक्रमस्ति तत्र अरकाः भवन्ति, नाभि भवति, नाभौ अरकाः स्थिताः भवन्ति। यदि नाभि नष्टं भवति तर्हि अरकाः न भवति, पुनः तद् वहीकूढुं न शक्नुवन्ति इव। यदा अरकाः नाभौ स्थिताः, नाभिः यदा नष्टा भवति तर्हि अरकाः विकीर्णाः भवन्ति इत्यर्थः। विकीर्णाः भवन्ति। तर्हि तस्मिन् विनष्टे हि कुलं विनष्टं न नाभिभङ्गे ह्यरका वहन्ति इति अस्ति। तदाकर्ण्य मदोत्कटः आह। एतत् श्रुत्वा मदोत्कटः उक्तवान्, यद्येवं तत् कुरुष्व यद् रोचते, भवद्भ्यः यद् रोचते तद् भवन्तः कुर्वन्तु इति। अर्थात् भवन्तः एवं भवदिच्छन्ति तत् कुर्वन्तु इति तस्मै सूचयति। अस्तु, यद्येवं तत् कुरुष्व यद् रोचते इति। तत् श्रुत्वा सः सत्वरं गत्वा तानाह। सः शृगालः इदानीम् एतत् श्रुत्वा सत्वरं गत्वा अन्यद्वीपी चित्रकः अनन्तरं तत्र काकः तयोः द्वयोः समीपं गत्वा वदति, भोः स्वामिनः महत्यवस्था वर्तते, तत् किं पर्यटितेन, तेन विना को अत्र अस्मान् रक्षिष्यति। तत्र उष्ट्रः अपि अस्ति, काकः अपि अस्ति, उष्ट्रः अपि अस्ति, द्वीपी अपि अस्ति। तेषां समीपं गत्वा एषः वदति, किं वदति? तेन विना इदानीं स्वामिनः महत्य अवस्था वर्तते, स्वामिनः कठिना अवस्था अस्ति, तत्र बहु कठिना स्थितिः अस्ति। तत्र किं करणीयं भवति? तेन विना को अत्र अस्मान् रक्षयिष्यति? यदि स्वामी नास्ति कः अस्मान् रक्षयिष्यति इति। तद्गत्वा तस्य क्षुद्रोगात् परलोकं प्रस्थितस्य स्वयं गत्वा आत्मशरीरदानं कुर्मः। एतत् शृगालः तत्र गत्वा एवं वदति। किं वदति? इदानीं वयं सः क्षुद्रोगात् परलोकं प्रस्थितः अस्ति सिंहः बुभुक्षया, तत्र गत्वा स्वयं गत्वा आत्मशरीरदानं कुर्मः, अस्माकं शरीरदानं कुर्मः इति। येन स्वामिप्रसादस्य अनृणतां गच्छामः। यदि वयं तत्र गत्वा अस्माकं शरीरं दद्मः, तेन किं भवति? अद्य पर्यन्तं सः अस्मासु यं प्रसादं कृतवान् तस्य ऋणं प्रत्यर्पितं भवति। अर्थात् एतावत् पर्यन्तं वयं तस्य ऋणेन वयं जीवितं कृतवन्तः, अस्माकम् अनृणता भवति, ऋणता पुनः भवति। उक्तं च लोके एवं कथितमस्ति। किं कथितमस्ति? आपदं प्राप्नुयात् स्वामी यस्य भृत्यस्य पश्यतः प्राणेषु विद्यमानेषु स भृत्यो नरकं व्रजेत्। एवमस्ति। कथमस्ति? आपदं प्राप्नुयात् सर्वं लोकतत्त्वानि आपदं प्राप्नुयात् स्वामी यस्य भृत्यस्य पश्यतः भृत्यस्य पुरतः यदि स्वामी आपदं प्राप्नुयात् अर्थात् सः तस्य किमपि भवति, अर्थात् शास्त्रेषु उक्तमस्ति सेवकस्य पश्यतः एव स्वामी आपदं प्राप्नोति,
सः सेवकः किं भवति तत्र प्राणेषु विद्यमानेषु स भृत्यो नरकं व्रजेत् सः जीवन्नपि नरकं गच्छति सः सेवकः प्राणेषु विद्यमानेषु सः जीवन्नपि किं भवति स भृत्यः नरकं व्रजेत् तदनन्तरं ते सर्वे बाष्पपूरितदृशः मतोत्कटं प्रणम्य उपविष्टाः तान् दृष्ट्वा मतोत्कटः आह भोः प्राप्तं दृष्टं वा किञ्चित् सत्त्वं ते सर्वे तस्य पुरतः गत्वा ते एवम् उपविष्टाः प्रणम्य उपविष्टाः मतोत्कटः पृष्टवान् अरे किमपि प्राणिविशेषं प्राप्तवन्तः वा अथ तेषां मध्यात् काकः प्रोवाच स्वामिन् वयं तावत् सर्वत्र पर्यटिताः वयं सर्वत्र गत्वा पर्यटनं कृतवन्तः परन्तु किं जातमित्युक्ते तत्र एवमस्ति तदद्य मां तत्र एवमस्ति वयं तावत् सर्वत्र अटिताः परन्तु किं जातम् इदानीं किमपि न प्राप्तम् अस्माभिः परं न किञ्चित् सत्त्वम् आसादितं दृष्टं वा तदद्य मां काकः वदति तदद्य मां भक्षयित्वा प्राणान् धारयतु स्वामी काकः स्वयम् आत्मशरीरदानाय सिद्धः सः वदति तदद्य मां भक्षयित्वा प्राणान् धारयतु स्वामी येन देवस्य आश्वासनं भवति किञ्चिदिव बुभुक्षा निवारिता भवेत् भवतः मम पुनः स्वर्गप्राप्तिरिति उक्तं च किम् उक्तम् अरे स्वाम्यर्थे यस्त्यजेत् प्राणान् भृत्यो भक्ति समन्वितः परं स पदमाप्नोति जरामरणवर्जितम् इति अस्ति अर्थात् स्वाम्यर्थे यः त्यजेत् प्राणान् स्वामिनः कृते यः प्राणान् त्यजति भक्ति समन्वितः भूत्वा सः किं प्राप्नोति जरामरणवर्जितं पदं प्राप्नोति सः स्वर्गं प्राप्नोति इति उक्तमस्ति तत् श्रुत्वा शृगालः वदति भोः स्वल्पकायः भवान् तव भक्षणात् स्वामिनः तावत् प्राणयात्रा न भवति एतत् सर्वं षड्यन्त्रं सः वदति भवान् स्वल्पकायः तव भक्षणात् स्वामिनः तावत् प्राणयात्रा न भवति अपरः दोषश्च भवति तावत् समुपत्यते किमस्ति अरे एतत् सर्वम् अभक्ष्य नियमः अस्ति तत्र भक्ष्यम् अपक्ष्यम् इति नियमः अस्ति काकमांसं चुनोच्छिष्टं स्वल्पं तदपि दुर्लभं भक्षितेनापि किं तेन येन न ज्ञायते तत्र एवमपि अस्ति काकमांसम् अनन्तरं शुनोच्छिष्टं स्वल्पं तदपि दुर्लभं किञ्चित् ईषदिव अस्ति तत् कृत्वा किं भवति तत्र शुनः उच्छिष्टं तदपि भक्षितेनापि तेन तृप्तिः न भवति तेन भवता तु स्वामिभक्तिः दर्शिता तृप्तिः येन न जायते येन तृप्तिः न जायते तत् भक्षितेनापि किं प्रयोजनं तत् केवलं पापाय भवेत् इति तत् दर्शिता स्वामिभक्तिः भवता गतं च अनृण्यं भर्तृपिण्डस्य प्राप्तश्च उभयलोके साधुवादः तद अपसर अग्रतः येन अहमपि स्वामिनं विज्ञापयामि सः वदति इदानीं भवान् भवतः स्वामिभक्तिं दर्शितवान् इदानीं भवतः भर्तृपिण्डस्य अनृण्यम् अप्राप्तः पूर्वम् उक्तं खलु अनृणतां प्राप्नोति इति इदानीं तत् प्राप्तं भवान् स्वयं सिद्धः जातः तेन कारणेन भवतः भर्तृपिण्डस्य इत्युक्ते तत्र एवमस्ति उभयलोकप्राप्तिं प्राप्नोति अर्थात् भवतः यद् ऋणम् अनृण्यं प्राप्तः इदानीम् अभवत् अनृण्यम् अभवत् भवतः साधुवादः भवति तदा अपसर अग्रतः येन अहमपि स्वामिनं विज्ञापयामि इदानीं सः गत्वा वदति किं वदति तथानुष्ठिते शृगालः सादरं प्रणम्य प्रोवाच बहु प्रणामपूर्वकं सः वदति स्वामिन् मां भक्षयित्वा अद्य प्राणयात्रां विधाय मम उभयलोकप्राप्तिं कुरु इति वदति एवं वदति सः मां भक्षयतु शृगालः वदति प्राणयात्रां विधाय मम उभयलोकप्राप्तिः भवतु मम इदानीं मम एतद् भवतु इत्युक्ते मम भक्षणेन मम उभयलोकप्राप्तिः भवतु उत्तमस्थानं इहलोके परलोके च उत्तमस्थानं प्राप्नोतु इति कथितं च स्वाम्यायत्या सदा प्राणा स्वाम्यायत्ता सदा प्राणाः भृत्यानाम् अर्जिता धनैः यतस्ततो न दोषोऽस्ति तेषां ग्रहणसः इति तत्र किं वदति तत्र एव स्वामी
भक्षयित्वा भवतः प्राणरक्षां करोतु, तत्र कोऽपि दोषः नास्ति तत्र स्वाम्यायत्तमेव एतत् सर्वं भवतः कृते एव अस्ति, अर्थात् एतेन कोऽपि दोषः नास्ति। अहं किञ्चित् शीघ्रम् अग्रे गच्छामि। अथ तच्छ्रुत्वा द्वीपी आह, भोः साधु उक्तं भवता, पुनर्भवान् अपि स्वल्पकायः। एतत् श्रुत्वा चित्रकः कथयति, किं कथयति? भवता उक्तं सम्यक्, भवान् अपि स्वल्पकायः, शृगालः कियदस्ति, भवान् अपि स्वल्पकायः, अनन्तरं स्वजातिः नखायुधत्वात् अभक्ष्य एव, तत्र भक्ष्याभक्ष्य नियमः अस्ति। नखायुधाः एते सर्वे नखैः जीवनं कुर्वन्ति, अर्थात् नखेन आक्रमणं कृत्वा अन्येषां जन्तूनां शरीरं विदार्य मांसाहारं कुर्वन्ति। तर्हि एते सर्वे कीदृशाः? नखायुधाः, स्वजातिनः, ते अभक्ष्याः इति नियमः अस्ति। उक्तं च किं? नाभक्ष्यं भक्षयेत् प्राज्ञः प्राणैः कण्ठगतैरपि विशेषात् तदपि स्तोगं लोकद्वय विनाशकम् इति पूर्णं षड्यन्त्रं करोति। तत्र कथं कथयति? नाभक्ष्यं भक्षयेत् प्राज्ञः प्राणैः कण्ठगतैरपि विशेषात् तदपि स्तोगं लोकद्वय विनाशकम् इति अस्ति। तत्र एवमस्ति, नखायुधाः प्राणोत्क्रमणस्थितिः आगता चेदपि प्राणैः कण्ठगतैरपि अभक्ष्यं न भक्षयेत् प्राज्ञः, अर्थात् एवमस्ति, यदा अभक्ष्यं स्वल्पमपि उत्तमैः प्राज्ञः न भक्षयेत्, तथा क्रियते चेत् तस्य लोकद्वयमपि नष्टं भवति, लोकद्वय विनाशकम् इति अस्ति। दर्शितं त्वया आत्मनः कौलीन्यम् अथवा साधुचेदमुच्यते। किमुच्यते? एतदर्थं कुलीनानां नृपा कुर्वन्ति संग्रहम् आदिमध्यावसानेषु न ते गच्छन्ति विक्रियाम् इति। भवतः कार्यं सम्पन्नं, भवान् भवतः कार्यं कृतवान्। इदानीं केवलमस्ति, लोके वदन्ति एतदर्थं कुलीनानां नृपा कुर्वन्ति संग्रहम्, अर्थात् नृपाः एतदर्थमेव तत्र एवं आदौ मध्ये अन्तेपि ते विकारं न प्राप्नुवन्ति, ते राज्ञा सह तिष्ठन्ति, तदर्थमेव तेषां संग्रहणं कुलीनानां कुर्वन्ति। भवान् कुलीनः, भवतः धर्माचरणं कृतम्, इदानीं भवान् अग्रे अहमपि स्वामिनं विज्ञापयामि। तथा अनुष्ठिते द्वीपी प्रणम्य मदोत्कटना स्वामिन् मम प्राणैः प्राणयात्रा। इदानीं चित्रकः पुरतः आगतः, सः वदति इदानीं मम शरीरेण भवान् जीवनयात्राम् अग्रे नयतु, दीयताम् अक्षयो वासः स्वर्गे, मम स्वर्गे अक्षयः वासः दीयताम्, मम विस्तार्यतां क्षितितले प्रभूततर यशः, एवं बहु ग्रेट् वदति सः। एवं वदति इदानीं मम भूमौ बहु कीर्तिः भवेत्, क्षितितले अहं पुनः अधिकाधिकं यशः प्राप्नोमि, तन्न अत्र विकल्पाः कार्यः इति, मम उपरि तत्र विकल्पः न करणीयः इति। मृतानां स्वामिनः कार्ये भृत्यानाम् अनुवर्तिनां भवे स्वर्गे अक्षयो वासः कीर्तिश्च धरणीतले। एवमपि अस्ति, मृतानां स्वामिनः कार्ये मृतानां भृत्यानाम् अनुवर्तिनां भवे स्वर्गे अक्षयो वासः। ये भृत्याः स्वामिनः कृते जीवनं त्यजन्ति तेषां किं प्राप्नोति? स्वर्गे अक्षयः वासः, धरणीतले कीर्तिश्च प्राप्नोति इति वदति। तच्छ्रुत्वा एतत् सर्वं क्रथनः शृण्वन्नस्मि। प्रथमं काकः आगतः, तदनन्तरं शृगालः आगतः, इदानीं चित्रकः आगतः। एतत् श्रुत्वा स्वयमेव क्रथनः अपि चिन्तितवान्, किम् अरे एवं परस्परं ते परस्परं रक्षणं कृतवन्तः, इदानीम् अहमपि कथयामि गत्वा मम शरीरेण भवान् आहारं करोतु इति, तर्हि एते त्रयः मिलित्वा मम रक्षणमपि एवमेवं किमपि उक्त्वा कुर्युः इति सः क्रथनकः चिन्तयति। एवमेव ते त्रयः कृतवन्तः, तर्हि एते त्रयः मिलित्वा ममापि रक्षणं करोति इति उष्ट्रः चिन्तयति। सः वदति, क्रथनकः चिन्तयामास, किम् एतैः तावत् सर्वैरपि शोभनानि वाक्यानि प्रोक्तानि, न च एकोऽपि स्वामिना विनाशितः। पश्यतु, ते सर्वे आत्मशरीरदानाय ते सर्वे आगतवन्तः, परन्तु स्वामिना एकोऽपि न विनाशितः। स्वामी कस्यापि मारणं न कृतवान्,
तदहमपि प्राप्तकालं विज्ञापयामि येन मम वचनमेते त्रयः अपि समर्थयन्ति। पश्यतु, सः वदति अहमपि गत्वा किञ्चित् वदामि, तत्र एतेन किं भवति, अहमपि तत्र प्राप्तकालं विज्ञापयामि येन मम वचनम् एते त्रयः अपि समर्थयन्ति, मम वचनमपि एते समर्थयन्ति, अर्थात् मम दोषः न भवति, अर्थात् मम वचनमपि एते प्रशंसन्ति इति कृत्वा सः तत्र वदति इति निश्चित्य प्रोवाच, भोः सत्यमुक्तं भवता, परं भवानपि न खायुतः, तत् कथं भवन्तं स्वामी भक्षयति? चित्रकमुद्दिश्य कृतनकः कथयति, अरे भवता उक्तं सत्यमेव, परन्तु भवानपि नखायुधः, भवानपि नखायुधः अस्ति खलु चित्रकः, तर्हि तत् कथं भवन्तं स्वामी भक्षयति? उक्तं च मनसापि स्वजात्यातां, मनसापि स्वजात्यानाम्, एकनिमेषः, अस्तु, तत्र येनाहं स्वामिनं अस्तु, स्वामी एवम् उक्त्वा मनसापि स्वजात्यातां यो निष्ठानि प्रचिन्तयेत् भवन्ति तस्य तान्येव इहलोके परत्र च, अर्थात् स्वजाति विषयक जनानाम् अनिष्टानि यः मनसापि चिन्तयति तस्य तु इहलोके परत्र च तस्य दोषः भवति इति उक्त्वा अपसर अग्रतः येन अहं स्वामिनं विज्ञापयामि इति तत्र गत्वा तत्र अहमेवं 5 निमेषेषु एतां कथां समापयामि, निमिषत्रये, किञ्चित् अहं जानामि समयः जातः, परन्तु एतां कथां वयम् अत्र समापयामः। तदा अपसर अग्रतः येन अहं स्वामिनं विज्ञापयामि, तथा अनुष्ठिते कृतनकः अग्रे स्थित्वा प्रणम्य उवाच, स्वामिन् एते तावत् अपक्ष्याः भवतां तावन्मम तन्मम प्राणैः प्राणयात्रा विधीयताम्। इदानीं कृतनकः पुरतः उक्तवान्, सः निश्चिन्तः अन्ये एतस्यापि रक्षणं कुर्युः इति, तदुक्त्वा चिन्तयित्वा सः वदति एते सर्वे अपक्ष्याः भवतां तन्मम प्राणैः प्राणयात्रा विधीयताम् येन मम उभयलोकप्राप्तिः भवति। उक्तं च न यज्वानोऽपि गच्छन्ति तां गतिं नैव योगिनः यां यान्ति प्रोच्छितप्राणाः स्वाम्यर्थे सेवकोत्तमाः। एवमस्ति लोके उक्तमस्ति, ये सेवक तत्र उक्तमस्ति यज्ञकर्तारः यज्वानः योगिनः वा या गतिं न प्राप्नुवन्ति तां गतिं स्वामिनः कृते प्राणान् अर्पितवन्तः सेवकाः प्राप्नुवन्ति इति उक्तमस्ति। एतत् केवलं एतावत् पर्याप्तम् अभवत्। एतावदेव श्रुत्वा किम् अभवत्, न यज्वानोऽपि गच्छन्ति तां गतिं नैव योगिनः यां यान्ति प्रोच्छितप्राण्यर्थे सेवकोत्तमाः इति एवम् अभिहिते सिंहानुज्ञाताभ्यां शृगालचित्रकाभ्यां किं कृतं, विधारितोभयकुक्षिः काकेन उत्पाटित नयनः कृतनकः प्राणान् अत्याक्षीत्। तावद् अभ्यन्तरे एतावत् कृतनकस्य मुखात् आगतं, तर्हि तस्मिन्नेव समये सिंह अनुज्ञाताभ्यां सिंहस्य अनुज्ञया शृगालकः अनन्तरं चित्रकः द्वौ मिलित्वा तस्य उभयकुक्षिः विदारितः, उष्टस्य कुक्षिद्वयमपि विदारितं, काकेन उत्पाटितनयनः सः, तस्य नयने तेन काकेन उत्पाटिते कृतनकः प्राणान् अत्याक्षीत्। ततश्च तैः तदा एवं तैः तद् किं भवति तत्र क्षुद्रपण्डितैः सर्वैः भक्षितः, सर्वैः मूर्खपण्डितैः, ते सर्वे मूर्खाः स्वं साधयितुं प्रयत्नं कृतवन्तः। पण्डितैः तथा न भवितव्यं, स्वं साधयितुं पाण्डित्यं न स्यात्, पाण्डित्यं तु परोपकाराय भवेत्। अन्ये क्षुद्रपण्डिताः भवन्ति, सर्वैः भक्षितः। अतोऽहं ब्रवीमि बहवः पण्डिता क्षुद्रा इति। तत्र तेन कारणेन अहं पूर्वम् उक्तवान्, एवमस्ति, तत्र मया पूर्वं सूचितमस्ति, तत्र कथमस्ति, बहवः पण्डिता क्षुद्रा सर्वे मायोपजीविनः कुर्यु कृत्यम् अकृत्यं वा उष्ट्रे काकादयो यथा इति। इदानीं तावत्पर्यन्तम् उक्त्वा
एषा कथा अत्र समाप्ता। हरिः ओम्। इदानीं धन्यवादः महोदयः। एकनिमेषः। इदानीम् एषा कथा तु अत्र समाप्ता। अस्माकम् अग्रिमे सप्ताहे वयम् इदानीम् एषा कथा अग्रिमसप्ताहे टिट्टिपसमुद्रकथा इति कथा भवति। अग्रिमे सप्ताहे टिट्टिपसमुद्रकथा इति कथा वयम् अग्रिमे सप्ताहे पश्यामः। धन्यवादः महोदय। बहु रुचिरा अद्यतनी कथा। अग्रिमरविवासरे पुनर्वयं कथां श्रोतुम् अत्रैव आगमिष्यामः। अद्यतनवर्गस्य विरामोऽपि प्रार्थनया भविष्यति। अहं नेहा भगिनीं प्रार्थयेत् कृपया प्रार्थया अद्यतनकक्षायाः विरामं करोतु इति। नेहा भगिनी। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवाद।